श्रीगुरुभ्यो नमः। ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। केशवमिश्रविरचित तर्कभाषायाम् अद्य सप्तमकक्ष्या निमित्तकारणनिरूपणम्। निमित्तकारणं तदुच्यते यन्न समवायिकारणं नाप्यसमवायिकारणम् अथ च कारणं तत् निमित्तकारणं। यथा वेमादिकं पटस्य निमित्तकारणम् इति ग्रन्थभागः। कारणम् इत्युक्ते नियतपूर्ववृत्ति इति, कार्यमित्युक्ते नियतपश्चाद्वृत्ति इति कार्यकारणलक्षणमुक्तं। कारणमित्येतत् त्रिविधमिति विभक्तं। समवायिकारणम्, असमवायिकारणं, निमित्तकारणम् इति। समवायिकारणं लक्षितं यत्समवेतं कार्यमुत्पद्यते तत्समवायिकारणम् इति। असमवायिकारणं लक्षितं समवायिकारणप्रत्यासन्नं कारणम् असमवायिकारणम् इति। इदानीं तद्भिन्नतया निमित्तकारणं निरूप्यते। समवायिकारण असमवायिकारण भिन्नं सत् कारणं यद्भवति तत् निमित्तकारणम् इति। इदानीं घटः उत्पद्यते इत्युक्ते घटः कार्यं, पटः उत्पद्यते इत्युक्ते पटः कार्यं। तस्य समवायिकारणं किम्, असमवायिकारणं किं, निमित्तकारणं किम् इत्युक्ते घटः मृदा तदवयवेषु समवायसम्बन्धेन वर्तमानं सत् उत्पद्यते। यतः अवयविनोः समवायसम्बन्धात्। अतः अवयवाः घटं प्रति समवायिकारणानि। एवम् अवयवद्वयसंयोगः घटस्य असमवायिकारणं। कुलालः इत्यादिकं निमित्तकारणं। पटं प्रति पटः समवायसम्बन्धेन तदवयवेषु तन्तुषु जायते इति कृत्वा अवयविनोः समवायसम्बन्धात् अवयवाः तन्तवः पटं प्रति समवायिकारणानि। तन्तुद्वयसंयोगः असमवायिकारणम्। एवं तन्तुवायः तुरी वेम इत्यादिकं निमित्तकारणम् इति। अत्र समवायिकारण असमवायिकारण भिन्नं सत् कारणं निमित्तकारणं। यथा वेमादिकं पटस्य निमित्तकारणम् इत्यादि ग्रन्थः प्रदर्शितः। इदानीं निमित्तकारणं केषां भवति इति विवृणोति। अभाव एव अभावस्य निमित्तकारणं भवति। भावपदार्थस्य तु समवायिकारणम् असमवायिकारणं निमित्तकारणम् इति त्रयमपि भवति। अभावपदार्थस्य तु इदं समवायिकारणम् इदम् असमवायिकारणम् इति वक्तुं न शक्यते। यतः द्वयोः पदार्थयोः सतो एव इदम् अस्य कारणम् इति वक्तुं शक्यते। अतः भावधर्मिणः समवायिकारणत्वम् असमवायिकारणत्वम् अभावपदार्थस्य उभयं न भवति, किन्तु निमित्तकारणं भवितुम् अर्हति इति निरूपयति। तदेतत् भावानामेव त्रिविधं कारणं
भावानां भावपदार्थानाम् इत्युक्ते द्रव्य गुण कर्म सामान्य विशेष समवायानां पदार्थानाम् एव समवायिकारणम् असमवायिकारणम् इति भवितुम् अर्हति। तत्र द्रव्यगुणकर्मणामेव कार्यत्वम् इति कृत्वा तेषामेव समवायिकारणम् असमवायिकारणम् इति भवति। भावपदार्थाः इत्युक्ते द्रव्यादिसमवायान्ताः, तत्र कार्यपदार्थाः इत्युक्ते द्रव्यगुणकर्मणामेव। यतः समवायस्य नित्यत्वात् तस्य कारणं न भवति, जातेः नित्यत्वात् तस्य कारणं न भवति। सामान्यम् इति नाम्ना या जातिरुच्यते तस्य नित्यत्वात् कारणं न भवति। विशेषः इति पदार्थस्यापि नित्यद्रव्यवृत्तिधर्मत्वात् तस्यापि पुनः कारणं न भवति, तस्यापि नित्यत्वात्। समवायः इति यः सम्बन्धः भवति सोऽपि नित्यः इति कृत्वा तस्यापि किमपि कारणं न भवति। अतः सामान्यविशेषसमवायानां पदार्थानां त्रयाणां कारणानि न भवन्ति, ते नित्यपदार्थाः। परन्तु नित्याः अनित्याः इति विभागः द्रव्यगुणकर्मणामेव भवति। अतः तत्र नित्यद्रव्याणां नित्यगुणानां नित्यकर्मणां कारणत्वमेव न भवति, कारणमेव न भवति किमपि। यतः तेषाम् अकार्यत्वात्। परमाणवः, द्रव्यपरमाणवः, गुणपरमाणवः, कर्म एते द्रव्ये एव एतद्विभागः। अतः भावपदार्थानामेव समवायिकारण असमवायिकारणनिर्वाहः, न तु अभावपदार्थस्य। अभावपदार्थस्य तु केवलं निमित्तकारणमेव भवति। अभावस्य तु निमित्तमात्रं, तस्य क्वचिदपि असमवायात्। अभावपदार्थः कुत्रापि समवायसम्बन्धेन न भवति इति कृत्वा तस्य समवायिकारणम् असमवायिकारणम् इति न भवति। यतः समवायः इत्येतत् भावद्वयधर्मत्वात्, समवायस्य भावद्वयधर्मत्वात् द्वयोः पदार्थयोः भावपदार्थयोः वर्तमानसम्बन्धः समवायः। अतः अभावपदार्थस्य समवायसम्बन्धो न भवति इति कृत्वा समवायिकारणं न भवति, असमवायिकारणमपि न भवति इति एतावत्पर्यन्तं कारणलक्षणनिरूपणं कृतम्। इतः परं प्रमाणस्य लक्षणान्तरम् उच्यते। सर्वमिदं किमर्थमापतितम् इत्युक्ते प्रमाणलक्षणनिरूपणावसरे प्रमाकरणं प्रमाणम् इत्युक्तं किल। तदर्थं का प्रमा इति प्रमायाः लक्षणं वक्तव्यम् आपतितं। किन्नाम करणम् इति करणस्य लक्षणं वक्तव्यम् आगतम्। करणलक्षणनिरूपणावसरे साधकतमं करणमिति कृत्वा साधकं नाम कारणम्, अतः कारणस्य लक्षणमुक्त्वा कारणभेदाः वक्तव्याः आपतिताः। इदानीं तत्सर्वम् उक्त्वा प्रमाणलक्षणं परिसमापयन् प्रमाणस्य लक्षणान्तरं किं न भवितुमर्हति, अन्यदार्शनिकैः उक्तरीत्या नैयायिकाः किमर्थं प्रमाणलक्षणं न स्वीकुर्वन्ति, प्रत्येकलक्षणं किमर्थं वदन्ति इत्यस्मिन् विषये विचारः क्रियते। मीमांसकाः वदन्ति अनधिगत अर्थगन्तृप्रमाणम् इति। तद् लक्षणं स्वीकर्तुं न शक्यते इति कृत्वा तत्र दोषं दर्शयित्वा नैयायिकाः नियतपूर्वं प्रमाणमित्युक्ते प्रमाकरणम् इति लक्षणं कृतवन्तः, अकुर्वन्। इदानीं मीमांसकलक्षणं किमिति पश्यामः। तदेतस्य त्रिविधस्य कारणस्य मध्ये यदेव कथमपि सातिशयं तदेव करणम्। कारणानि त्रिविधानि भवन्ति, समवायिकारणम्, असमवायिकारणं, निमित्तकारणम् इति। त्रिषु मध्ये किं करणं भवति इत्युक्ते यद्
साधकतमं भवति, यद् विशिष्टं कारणं भवति तदेव करणं भवति इति तेन व्यवस्थितं एतल्लक्षणं प्रमाकरणं प्रमाणम् इति। यत् कारणं विशिष्टं भवति तदेव कारणं साधकतमं भवति। अतः साधकतमं करणम्, अतः प्रमायाः करणं प्रमाणम् इति कृत्वा प्रमाणलक्षणम् एतावता नैयायिकैः निरुक्तम्। इदानीं कश्चन पृच्छति, मीमांसकाः अनधिगत अर्थगन्तृप्रमाणम् इति लक्षयन्ति, किमर्थं तद् भवद्भिः न स्वीक्रियते इत्युक्ते वदति यत्तु अनधिगतार्थगन्तृप्रमाणम् इति लक्षणं तदस्माभिः नाङ्गीक्रियते। यतः एकस्मिन्नेव घटे घटोऽयम् इति धारावाहिकज्ञानानां गृहीतग्राहिणाम् अप्रामाण्यप्रसङ्गात् इत्युक्ते मीमांसकाः वदन्ति अनधिगत अर्थगन्तृप्रमाणम्। कश्चन अर्थः एतावत्पर्यन्तं न अधिगतश्चेत् तमर्थं यद् गमयति तदेव प्रमाणम् इति लक्षणं ते कुर्वन्ति। यो अर्थः एतावत्पर्यन्तम् अनधिगतः, अगृहीतः, अप्राप्तः, तादृशस्य अर्थस्य ग्रहणार्थम् अथवा अधिगमार्थं च यद् उपयुज्यते तस्यैव प्रमाणम् इति लक्षणं कर्तुं शक्यते इति वदन्ति। परं तद् न गृहीतुं शक्यते, यतः इदानीं घटः इति पदार्थः सः चक्षुषा गृह्यते। अतः इन्द्रिय अर्थ सन्निकर्षात् अयं घटः इति ज्ञानं जातम्। अयं घटः इति ज्ञानार्थं यद् उपयुज्यते, इतः पूर्वम् अयं घटः इति ज्ञानं न जातम्, इदानीं घटदर्शनात् घटज्ञानं जातम्। अतः घटदर्शनम् इति चक्षुरिन्द्रियसन्निकर्षः, घटस्य चक्षुरिन्द्रियस्य च सम्बन्धः प्रमाणम् इति स्वीकर्तव्यम्। अतः अनधिगत अर्थगन्तृप्रमाणम् इति लक्षणं वक्तुं शक्यते इति मीमांसकाः वदन्ति। नैयायिकाः तत् खण्डयन्ति। यतः एकवारं घटं दृष्ट्वा अयं घटः इति ज्ञानं जायते, अनन्तरं पुनः अयं घटः इति धारावाहिकज्ञानं जायते। एकां गां दृष्ट्वा इयं गौः इति ज्ञायते, पुनः अन्यगोदर्शनेन इयमपि गौः इति ज्ञानं जायते, अथवा एकस्या एव गोः दर्शनेन इयं गौः इति प्रतिक्षणं भिन्न अनेक ज्ञानानि जायन्ते। इदानीं प्रथमक्षणावसरे एतावत्पर्यन्तं यदा गौः इति ज्ञानमेव न जातं, घटः इति ज्ञानमेव न जातं, तदा घटः इति ज्ञानार्थं चक्षुषा दर्शनम् आवश्यकं जातं। तदा इन्द्रियं प्रमाणमिति स्वीकृतम्, इन्द्रियसन्निकर्षः प्रमाणमिति स्वीकृतम्। अनन्तरं पुनः घटं दृष्ट्वा घटः इति ज्ञानं जायते, तदपि प्रत्यक्षमेव, तत्रापि इन्द्रियं प्रमाणमेव। तदा एकस्यैव वस्तुनः अनेकपर्यायदर्शने, अनेकपर्यायज्ञाने तत्र इन्द्रियमेव कारणं भवति। यदा यदा पश्यति तदा तदा अयं गौः, अयं घटः, इयं गौः इत्यादि ज्ञानानि जायन्ते। पूर्वम् एकवारं घटः इति गृहीतः, अतः घटग्रहणे इन्द्रियार्थसन्निकर्षः कारणम् इति तदेव प्रमाणम् इति वदामि। अनन्तर द्वितीयवारं वा तृतीयवारं वा घटदर्शने चक्षुः प्रमाणं न भवति इति वक्तुं शक्यते वा? न शक्यते।
अतः धारावाहिकज्ञाने अपि इन्द्रियार्थसन्निकर्षस्य कारणत्वात् इन्द्रियार्थसन्निकर्षः प्रमाणम् एव भवति। अतः अधिगत अर्थगन्तृ अपि प्रमाणं भवति, अनधिगत अर्थगन्तृ अपि प्रमाणं भवति इति कृत्वा प्रमाणमित्युक्ते प्रमायाः करणं प्रमाणम् इत्येव लक्षणीयं, न तु सा प्रमा इतः पूर्वं गृहीता वा इतः परमपि द्वितीयवारं गृह्यते वा तृतीयवारं गृह्यते वा इत्यत्र विचारो नास्ति, विशेषो नास्ति। अतः अनधिगत अर्थगन्तृप्रमाणम् इति प्रमाणलक्षण अपेक्षया प्रमाकरणं प्रमाणम् इति लक्षणमेव वरं श्रेष्ठं विशिष्टम् इति कृत्वा नैयायिकाः मीमांसकमतसम्मतलक्षणम् अनधिगतार्थगन्तृप्रमाणम् इत्येतल्लक्षणं विहाय निराकृत्य प्रमाकरणं प्रमाणम् इति स्वीकृतवन्तः। तदेव उच्यते अत्र वाक्यद्वये, यत्तु अनधिगतार्थगन्तृप्रमाणमिति लक्षणं तन्न एकस्मिन्नेव घटे घटोऽयं इति धारावाहिकज्ञानानां गृहीतग्राहिणाम् अप्रामाण्यप्रसङ्गात् प्रथमपर्यायग्रहणे अयं घटः इति ज्ञानं प्रमाणम्, अनन्तरं द्वितीयपर्यायं तृतीयपर्यायं गृहीतं चेत् तत्र प्रामाण्यं नास्ति इति वक्तव्यं भवति वा? न भवति। अतः अनधिगतार्थगन्तृप्रमाणमिति लक्षणं निराकर्तव्यं, प्रमाकरणं प्रमाणमित्येव लक्षणं स्वीकर्तव्यं। तत्र पुनः एकः संशयः, न च अन्यक्षणविशिष्टविषयीकरणात् अनधिगतार्थगन्तृता। प्रत्यक्षेण सूक्ष्मकालभेदानां कल्पनात् इति फलभेदग्रहे हि क्रिया आदि संयोगान्तानां चतुर्णां यौगपद्याभिमानो न स्यात्। क्रिया क्रियातः विभागः, विभागात् पूर्वसंयोगनाशः, ततः उत्तरसंयोगः इति, अथवा उत्तरसंयोगोत्पत्तिः इति सः वदति। इदानीं धारावाहिकज्ञाने अप्रामाण्यप्रसङ्गः इति यो दोषः उक्तः नैयायिकैः मीमांसकलक्षणे, तदुपरि एकः प्रश्नः क्रियते। किमिति? अन्यविशिष्टविषयीकरणात् एकस्मिन् क्षणे अयं घटः इति ज्ञानं जातं, तदा अनधिगतार्थ एव गृहीतः, अतः तत् प्रमाणमिति वक्तव्यम्। अपरस्मिन् क्षणे पुनः स एव विषयः गृह्यते इति नास्ति, क्षणभेदेन अर्थभेदात् ज्ञानभेदाच्च, यतः तदा पुनः अनधिगत अर्थगन्तृत्वमेव वर्तते द्वितीयक्षणादिष्वपि। अतः धारावाहिकज्ञाने अधिगतार्थगन्तृप्रमाणम् इति वक्तुं न शक्यते, अनधिगतार्थत्वमेव वर्तते इति यदा वदामि तदा तदा वस्तुतः एकस्मिन् क्षणे किमपि ज्ञानं नोत्पद्यते, तत्र क्रियायाः क्षणभेदः आवश्यक एव। कथमित्युक्ते, एकत्र संयोगो भवति, एकत्र विभागो भवति इत्युक्ते, प्रथमं संयुक्तयोः पदार्थयोः क्रिया प्रथमक्षणे उत्पद्यते, अनन्तरं क्रियातः विभागः भवति, विभागात् तृतीयक्षणे
पूर्वदेशसंयोगनाशः भवति। अनन्तरम् उत्तरक्षणे चतुर्थक्षणे उत्तरदेशसंयोगो भवति। एवं रीत्या एकः पदार्थः एकथा ग्राह्यः इत्युक्ते एकस्मिन्नेव क्षणे तद्भवितुं नार्हति। इदानीं चक्षुरिन्द्रियेण घटस्य यदा सन्निकर्षः भवति, सम्बन्धः भवति, तदा अयं घटः इति ज्ञानं जायते उक्तं। धारावाहिकक्षणे तद्भवितुं नार्हति इत्यस्य समाधानस्य धारावाहिकज्ञानम् इत्युक्ते अयं घटः अयं घटः अयं घटः इति ज्ञानम् एकस्मिन्नेव क्षणे न जायते। परस्मिन् क्षणे पुनः घटदर्शनं, परस्मिन् क्षणे पुनः घटदर्शनम्, एवं रीत्या बहुकालघटदर्शनं बहुकालधारावाहिकज्ञानजनकम्। तत्र प्रथमं चक्षुः वस्तुना सन्निकृष्यते, द्वितीयक्षणे अयं घटः इति ज्ञानं जायते। एवं प्रथमक्षणे एकः पदार्थः एकेन सम्बध्यते, अनन्तरम् अपरेण सम्बद्धव्यम् इत्युक्ते प्रथमक्षणे तत्र क्रिया उत्पाद्य, अनन्तरं तस्मात् विभागः कर्तव्यः, अनन्तरम् अपरेण सह संयोगः वक्तव्यः। इत्युक्ते प्रथमक्षणे क्रिया, द्वितीयक्षणे पूर्वदेशेन सह संयोगनाशः, तृतीयक्षणे उत्तरदेशेन संयोगः। इत्येवं रीत्या उत्तरदेशसंयोगः इति क्षणभेदेनैव इदं सिद्ध्यति, न तु एकस्मिन् क्षणे। अतः धारावाहिकज्ञाने एकस्मिन्नेव क्षणे इदं जायते, अन्यस्मिन् क्षणे पुनः अधिगतार्थगन्तृत्वमेव इति वक्तुं न शक्यते। क्रियातो विभागः, विभागात् पूर्वदेशसंयोगनाशः, ततः उत्तरदेशसंयोगः। इत्येवं रीत्या एकस्मिन् ज्ञाने बहुक्षणानां कारणता वर्तते, आवश्यकता वर्तते, एकस्मिन्नेव क्षणे तद् न भवति। अतः यदा यदा अयं घटः इति ज्ञानम् उत्पद्यते तदा तदा परस्परं बहुवार इन्द्रियसन्निकर्षः आवश्यक एव भवति इति कृत्वा यदा यदा इन्द्रियं वस्तुना सन्निकृष्यते तदा तदा अयं घटः इति ज्ञानं जायते। इत्येवं रीत्या धारावाहिकज्ञानम् अधिगतार्थगन्तृ न भवति, अनधिगतार्थगन्तृ च न भवति। इत्येवं तल्लक्षणनिराकरणं कृत्वा प्रमाकरणमेव प्रमाणम् इति लक्षणम् अत्र स्वीकृतम्। अनन्तरं ननु प्रमायाः कारणानि बहूनि सन्ति, प्रमातृप्रमेयादीनि, तान्यपि किं न करणानि उत न इत्युच्यते। प्रमाजनने प्रमाता प्रमेयम् अपि कारणं भवति, प्रमाणमेव इति नास्ति। तयोः किमर्थं कारणत्वम् अथवा करणत्वं नोच्यते इति चेत् सत्यपि प्रमातरि प्रमेये च प्रमा अनुत्पत्तेः इन्द्रियसंयोगादि सत्यपि सति अविलम्बेन प्रमोत्पत्तेः इन्द्रियसंयोगादिः एव करणम्। इन्द्रियसंयोगादिकं प्रमाणम्। इदानीं प्रमेयमस्ति, प्रमातापि वर्तते। यदि प्रमाणं नास्ति तर्हि प्रमाणोत्पद्यते। इत्युक्ते प्रमाणम् इन्द्रियं, चक्षुरिन्द्रियं, प्रमाता व्यक्तिः, प्रमेयं घटः। कश्चन व्यक्तिरस्ति, कश्चन पदार्थो वर्तते, तथापि घटादिकम् अयं घटः इति ज्ञानोत्पत्तौ इन्द्रियसापेक्षं भवति। इन्द्रियदर्शनं यदा भवति तदैव अयं घटः इति ज्ञानं जायते, न तु प्रमाता प्रमेयम् अस्ति चेत् विना इन्द्रियसन्निकर्षं कश्चन अन्धः भवति, तस्य इन्द्रियं घटेन सम्बद्धुं न शक्यते। स तु वर्तते प्रमातृत्वेन, घटो अस्ति प्रमेयत्वेन, तथापि अयं घटः इति ज्ञानं नोत्पद्यते, यतः इन्द्रियसन्निकर्ष अभावात्। अतः प्रमाणमेव विशिष्टं कारणं प्रमेयापेक्षया प्रमात्रपेक्षया।
इति कृत्वा तस्यैव करणत्वम्। प्रमायाः साधकत्व अविशेषेपि अनेनैव उत्कर्षेण अस्य प्रमाणादिभ्यः अतिशयितत्वात् अतिशयितं साधकं साधकतमं तदेव करणम् इत्युक्तम्। प्रमात्रादिभ्यः इति वक्तव्यं तत्र समीकुर्वन्तु ग्रन्थे। प्रमायाः साधकतमत्व अविशेषेपि अनेनैव उत्कर्षेण अस्य प्रमात्रादिभ्यः अतिशयितत्वात् प्रमाणस्य प्रमात्रपेक्षया अतिशयितत्वं प्रमेयापेक्षया अतिशयितत्वम्। अतः अतिशयितं साधकं साधकतमं तदेव करणम् इत्युक्तम्। प्रमाणस्यैव करणत्वम्। अतः इन्द्रियसंयोगादिरेव प्रमाकरणत्वात् प्रमाणं न प्रमात्रादि। प्रमाता करणं न भवति, प्रमाता कारणं भवति, प्रमेयं कारणं भवति, प्रमाणञ्च करणं भवति इति कृत्वा तस्यैव विशेषः इति। तानि च प्रमाणानि चत्वारि। तथा च न्यायसूत्रं प्रत्यक्ष अनुमान उपमान शब्दाः प्रमाणानि इति। एवञ्च प्रमाकरणं प्रमाणम् इति लक्षणमुक्त्वा अनन्तरं विभागः क्रियते। प्रमाणानि चत्वारि प्रत्यक्षम् अनुमानम् उपमानं शब्दः इति विभज्य इतः परम् एकैकस्य लक्षणमुच्यते। इतः परं प्रत्यक्षलक्षणमुच्यते, अनुमानलक्षणमुच्यते, उपमानलक्षणमुच्यते, शब्दलक्षणमुच्यते। तावता प्रमाणमित्येतत् पर्यवसन्नं भवति इति शम्। श्रीगुरुभ्यो नमः।